अथ तृतीयः सर्गः। तेषामञ्जलिपद्मानि प्रगृहीतानि सर्वशः प्रतिगृह्याब्रवीद्राजा तेभ्यः प्रियहितम् वचः। अहोऽस्मि परमप्रीतः प्रभावश्चातुलो मम यन्मे ज्येष्ठम् प्रियम् पुत्रम् यौवराज्यस्थमिच्छथ इति प्रत्यर्चितान् राजा ब्राह्मणानिदमब्रवीत्। वसिष्ठम् वामदेवम् च तेषामेवोपशृण्वताम्। चैत्रः श्रीमानयम् मासः पुण्यः पुष्पितकाननः यौवराज्याय रामस्य सर्वमेवोपकल्प्यताम्। राज्ञस्तु परते वाक्ये जनघोषो महानभूत् शनैस्तस्मिन् प्रशान्ते च जनघोषे जनाधिपः। वसिष्ठम् मुनिशार्दूलम् राजा वचनमब्रवीत्। अभिषेकाय रामस्य यत्कर्म सपरिच्छदम् तदद्य भगवन् सर्वमाज्ञापयितुमर्हसि। तच्छ्रुत्वा भूमिपालस्य वसिष्ठो मुनिसत्तमः आदिदेशाग्रतो राज्यस्थितान् युक्तान् कृताञ्जलीन् सुवर्णादीनि रत्नानि बलीन् सर्वौषधीरपि शुक्लमाल्यानि लाजांश्च पृथक् च मधुसर्पिषी आहतानि च वासांसि रथम् सर्वायुधान्यपि चतुरङ्गबलम् चैव गजम् च शुभलक्षणम् चामरव्यजने चोभे ध्वजम् छत्रम् च पाण्डुरम् शतम् च शातकुम्भानाम् कुम्भानामग्निवर्चसाम् हिरण्यशृङ्गमृषभम् समग्रम् व्याघ्रचर्म च यच्चान्यत्किञ्चिदेष्टव्यम् तत्सर्वमुपकल्प्यताम्। उपस्थापयत प्रातरज्ञकारे महीपतेः अन्तःपुरस्य द्वाराणि सर्वस्य नगरस्य च चन्दनस्रग्भिरर्च्यन्ताम् धूपैश्च घ्राणहारिभिः प्रशस्तमन्नम् गुणवद्दधि क्षीरोपसेचनम् द्विजानाम् शतसाहस्रम् यत्र काममलम् भवेत् सत्कृत्य द्विजमुख्यानाम् श्वः प्रभाते प्रदीयताम्। घृतम् दधि च लाजाश्च दक्षिणाश्चापि पुष्कलाः सूर्येऽभ्युदितमात्रेष्वो भविता स्वस्ति वाचनम्। ब्राह्मणाश्च निमन्त्र्यन्ताम् कल्प्यन्तामासनानि च आबध्यन्ताम् पताकाश्च राजमार्गश्च सिच्यताम्। सर्वे च तालापचरा गणिकाश्च स्वलङ्कृताः कक्ष्याम् द्वितीयामासाद्य तिष्ठन्तु नृपवेश्मनः। देवायतनचैत्येषु सान्नभक्ष्याः सदक्षिणाः उपस्थापयितव्यास्युर्माल्ययोग्याः पृथक् पृथक् दीर्घासि बद्धगोधाश्च सन्नद्धा मृष्टवाससः। महाराजाङ्गणम् शूराः प्रविशन्तु महोदयम् एवम् व्यादिश्य विप्रौ तु क्रियास्तत्र विनिष्ठितौ चक्रतुश्चैव यच्छेषम् पार्थिवाय निवेद्य च कृतमित्येव चाब्रूतामभिगम्य जगत्पतिम्। यथोक्तवचनम् प्रीतौ हर्षयुक्तौ द्विजोत्तमौ ततः सुमन्त्रम् द्युतिमान् राजा वचनमब्रवीत्। रामः कृतात्मा भवता शीघ्रमानीयतामिति स तथेति प्रतिज्ञाय सुमन्त्रो राजशासनात् रामम् तत्रानयाञ्चक्रे रथेन रथिनाम् वरम्। अथ तत्र सहासीनास्तदा दशरथम् नृपम् प्राच्योदीच्या प्रतीच्याश्च दाक्षिणात्याश्च भूमिपाः म्लेच्छाश्चार्याश्च ये चान्ये वनशैलान्तवासिनः उपासाञ्चक्रिरे सर्वे तम् देवा वासवम् यथा तेषाम् मध्ये स राजर्षिर्मरुतामिव वासवः। प्रासादस्थो दशरथो ददर्शायाम् तमात्मजम् गन्धर्वराजप्रतिमम् लोके विख्यातपौरुषम् दीर्घबाहुम् महासत्त्वम् मत्तमातङ्गगामिनम् चन्द्रकान्ताननम् राममतीव प्रियदर्शनम् रूपौदार्यगुणैः पुंसाम् दृष्टिचित्तापहारिणम् घर्माभितप्ताः पर्जन्यम् ह्लादयन्तमिव प्रजाः न ततर्पसमायान्तम् पश्यमानो नराधिपः अवतार्य सुमन्त्रस्तु राघवम् स्यन्दनोत्तमात् पितुः समीपम् गच्छन्तम् प्राञ्जलिः पृष्ठतोऽन्वगात्
सतम् कैलासशृङ्गाभम् प्रासादम् रघुनन्दनः आरुरोह नृपम् द्रष्टुम् सहसा तेन राघवः सप्राञ्जलिरभिप्रेत्य प्रणतः पितुरन्तिके नाम स्वम् श्रावयन् रामो ववन्दे चरणौ पितुः तम् दृष्ट्वा प्रणतम् पार्श्वे कृताञ्जलिपुटम् नृपः गृह्याञ्जलौ समाकृष्य सस्वजे प्रियमात्मजम् तस्मै चाभ्युद्यतम् सम्यङ् मणिकाञ्चनभूषितम् दिदेश राजा रुचिरम् रामाय परमासनम् तथासनवरम् प्राप्य व्यदीपयत राघवः स्वयैव प्रभया मेरुमुदये विमलो रविः तेन विभ्राजिता तत्र सा सभापि व्यरोचत विमलग्रहनक्षत्रा शारदी द्यौरिवेन्दुना तम् पश्यमानो नृपतिस्तुतोष प्रियमात्मजम् अलङ्कृतमिवात्मानमादर्शतलसंस्थितम् सतम् सुस्थितमाभाष्य पुत्रम् पुत्रवताम् वरः उवाचेदम् वचो राजा देवेन्द्रमिव कश्यपः ज्येष्ठायामसि मे पत्न्याम् सदृश्याम् सदृशः सुतः उत्पन्नस्त्वम् गुणज्येष्ठो मम रामात्मजः प्रियः त्वया यतः प्रजाश्चेमाः स्वगुणैरनुरञ्जिताः तस्मात् त्वम् पुष्ययोगेन यौवराज्यमवाप्नुहि कामतस्त्वम् प्रकृत्यैव निर्णीतो गुणवानिति गुणवत्यपि तु स्नेहात् पुत्र वक्ष्यामि ते हितम् भूयो विनयमास्थाय भव नित्यम् जितेन्द्रियः कामक्रोधसमुत्थानि त्यजस्व व्यसनानि च परोक्षया वर्तमानो वृत्त्या प्रत्यक्षया तथा अमात्यप्रभृतिः सर्वाः प्रजाश्चैवानुरञ्जय कोष्ठागारायुधागारैः कृत्वा सन्निचयान् बहून् इष्टानुरक्तप्रकृतिर्यः पालयति मेदिनीम् तस्य नन्दन्ति मित्राणि लब्ध्वा मृतमिवामराः तस्मात् पुत्रत्वमात्मानम् नियम्यैवम् समाचर तच्छ्रुत्वा सुहृदस्तस्य रामस्य प्रियकारिणः त्वरिताः शीघ्रमागत्य कौसल्यायै न्यवेदयन् सा हिरण्यम् च गाश्चैव रत्नानि विविधानि च व्यादिदेशप्रियाख्येभ्यः कौसल्या प्रमदोत्तमा अथाभिवाद्य राजानम् रथमारुह्य राघवः ययौ स्वम् द्युतिमद्वेष्मजनौघैः प्रतिपूजितः ते चापि पौरा नृपतेर्वचस्तच्छ्रुत्वा तदा लाभविवेष्टमाशु नरेन्द्रमामन्त्र्य गृहाणि गत्वा देवान् समानर्चुरभिप्रहृष्टाः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 3. सर्गः।